श्रीलक्ष्मीनृसिंहहृदयस्तोत्र अस्य श्रीलक्ष्मीनृसिंहहृदयमहामन्त्रस्य प्रह्लादऋषिः श्रीलक्ष्मीनृसिंहो देवता अनुष्टुप्छन्दः मम ईप्सितार्थसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् सत्यं क्षीराम्भो निधिमध्यगम् योगारूढम् प्रसन्नास्यम् नानाभरणभूषितम् महाचक्रम् महाविष्णुम् त्रिनेत्रम् च पिनाकिनम् श्वेताहिवासम् श्वेताङ्गम् सूर्यचन्द्रादिपार्श्वगम् श्रीनृसिंहम् सदा ध्यायेत्कोटिसूर्यसमप्रभम् अथ मन्त्रः ॐ नमो भगवते नरसिंहाय देवाय नमः अथ हृदयस्तोत्रम् श्रीनृसिंहः परब्रह्म श्रीनृसिंह परमं शिवः नृसिंह परमो विष्णो नृसिंह सर्वदेवता नृशब्देनोच्यते जीवः सिंहशब्देन च स्वरः तयैरैक्यम् श्रुतिप्रोक्तम् यः पश्यति स नृसिंहाद्देवा जायन्ते लोकास्थावरजङ्गमा नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरम् राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतम् नृसिंहभक्ता भक्ताये लोके ते ज्ञानिनम् इति रिताः विरक्तादयायुक्तः सर्वभूतसमेक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्यं यस्य सर्वेपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगताम् हेतुः बहिर्यायावलम्बनः मायया वेदितात्मा च सुदर्शनसमाक्षरः वासुदेवो मयातीतो नारायणसमप्रभा निर्मलो निरहङ्कारो निर्माल्यो ये निरञ्जनः सर्वेषां चापि भूतानाम् हृदयाम् भोजवासकः अतिप्रेष्टः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मनसंशयः केचिन्मूढा वदन्त्येव अवतारमनीश्वरं नृसिंह परमात्मानं सर्वभूतनिवासिनम् तस्य दर्शनमात्रेण सूर्यास्यालोकवद्भवेत् सर्वं नृसिंहये वेति सङ्ग्रहात्मासु दुर्लभः नारसिंहः परं दैवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति ओङ्कारेभ्यश्च पूतात्मा ओङ्कारैकप्रबोधितः ओङ्कारो मन्त्रराजश्च लोके मोक्षप्रदायकः नृसिंहभक्ता ये लोके निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापैर्प्रमुच्यते सकारो जीववाचि स्याधिकारः परमेश्वरः हकाराकारयेक्यम् महावाक्यं ततो भवेत् ओङ्कारजाप्रेतमुक्तिः काश्यां मरणं तथा नृसिंहस्मरणादेव मुक्तिर्भवति नान्यथा तस्मात् सर्वप्रयत्नेन मन्त्रराजमिति ध्रुवम् सर्वेषां चापि वेदानां देवतानाम् तथैव च सर्वेषां चापि शास्त्राणाम् तात्पर्यं नृहरौ हरौ श्रीरामतापनीयस्य गोपालस्यापितापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीम् श्रीमन्मन्त्रमहाराजा नृसिंहतः श्रीनृसिंहो नमस्तुभ्यम् श्री नृसिंहो भगवान्माता श्रीनृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलम् समाप्नोति तवदाप्नोति मन्त्रतः षण्णवत्यश्च करणि यावती तृप्तिरिष्यते पितॄणाम् तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितम् तत्तु लक्ष्मीनृसिंहस्य भक्तिमात्रावगोचरम् सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंहस्मरणा लोके तारकम् भवतारकम् वाराब्धौ सततम् पततां नृणाम् नृसिंहमन्तराजोयम् नाविको भाष्यते बुधैः यमपाशेण बद्धानां पङ्गुं वै तिष्ठताम् नृणाम् नृसिंहमन्तराजोयम् ऋषयः परिकीर्तितः भवसर्पेण दंष्ट्राणाम् विवेकगतचेतसाम् नृसिंहमन्त्रराजोयम् गारुडो मन्त्र उच्यते अज्ञानतमसाम् नृणामन्धवन्भ्रान्तचक्षुषाम् नृसिंहमन्त्रराजोऽयम् प्रयासम् परिकीर्तितः तापत्रयाग्निदग्धानाम् छायासंश्रयमिच्छताम् नृसिंहमन्त्रराजश्च भक्तमानसपञ्जरम् नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम् वेदान्तवनमध्यस्त हरिणी मृग इष्यते नृसिंहनीलमेघस्य सन्दर्शनविशेषतः मयूरा भक्तिमन्तश्च नृत्यन्तिप्रीतिपूर्वकम् अन्यत्र निर्गता वाला मातरं परिलोकय यथा यथा हितुष्यन्ते नृसिंहास्यावलोकनात् श्रीनृसिंह पादाब्जं पादाब्जम् नत्वारङ्गप्रवेशिता मदीयबुद्धिवनिता नटीनृत्यतिसुन्दरी श्रीमन् रुसिंहपदाब्जा मधुपीत्वा मदोन्मदः मदीया बुद्धिमालोक्या बुद्धि मूढा निन्दन्ति माधवम् श्रीमन् ृसिंहपदाब्जरेणुम् विधिसुभक्षणम् मदीय चित्तःहंसोऽयं मनोऽवश्यम् न याति मे श्रीनृसिंहः पितामह्यं माता च नरकेसरी वर्तते ता भुवौ नित्यं रौवहौ परियामि वै सत्यं सत्यं पुनः सत्यं नृसिंहः शरणं मम अहो भाग्यम् अहो भाग्यं, भाग्यं नारसिंहो गतिर्मम श्रीमन् नृसिंहपदाब्जद्वन्द्वं मे हृदये सदा वर्ततां वर्ततां नित्यं दृढभक्तिम् प्रयच्छ मे नृसिंहतुष्ठो भक्तोऽयम् भुक्तिम् मुक्तिं प्रयच्छति नृसिंहहृदयम् यस्तु पठेन्नित्यम् समाहितः नृसिंहत्वम् समाप्नोति नृसिंहः सम्प्रीसदति त्रिसन्ध्यं यः पठेन्नित्यम् मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र भवेत् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गतिम् इति भविष्योत्तरपुराणे प्रह्लादकथितं श्रीलक्ष्मीनृसिंहहृदयस्तोत्रम्